नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। विश्वविद्यालय अनुदान आयोगस्य बृहत् घोषणा। विश्वविद्यालय अनुदान आयोगेन महती घोषणा कृता यत् सम्प्रति विद्यावारिधि निमित्तं प्रवेशिका परीक्षायाः आवश्यकता नास्ति। जातीय योग्यता परीक्षायाः अङ्कानाम् आधारेण विद्यावारिधेः चयनं भविष्यति। पूर्व प्रवेशिका परीक्षायाः आधारेण चयनम् अभवत्। अधुना सर्वेषु महाविद्यालयेषु अस्याः विधेः प्रचलनं भविष्यति इति विश्वविद्यालय अनुदान आयोगः वदति। प्रथमतः नवमपर्यन्तं वार्षिकपरीक्षायाः परिणामः। एप्रिल् मासस्य द्वितीयदिनाङ्के प्रथमतः नवमपर्यन्तं परीक्षायाः परिणामः आगमिष्यति इति सूचना अस्ति। राज्ये 2 एप्रिल्तः नूतनं शैक्षणिकवर्षं प्रारभ्यते। तस्मिन् दिने प्रथमतः नवमश्रेणीपर्यन्तं छात्राणां समाहार मूल्याङ्कनस्य परीक्षाफलं प्रकाशितं भविष्यति। सर्वेषां जिल्लाशिक्षा पदाधिकारिणाम् ओडिशा विद्यालय शिक्षा कार्यक्रम प्राधिकरणेन निर्देशः दत्तः अस्ति। केजरीवालस्य गृहीतस्य विषये संयुक्त राष्ट्रसङ्घस्य प्रतिक्रिया। दिल्ली मुख्यमन्त्री अरविन्द केजरीवालस्य गृहीतस्य विषये संयुक्त राष्ट्रसङ्घः प्रतिक्रिया ददाति। संयुक्त राष्ट्रसङ्घः अवदत् यत् भारते अन्येषु च देशेषु निर्वाचनकाले जनानां राजनैतिक नागरिकता अधिकारस्य रक्षणक्षेत्रे विश्वसंस्थायाः दृष्टिः अस्ति इति संघस्य प्रवक्ता अवदत्। सेतुतः बस् यानं पतितः 45 जनानां प्राणाः नष्टाः। ह्यः दक्षिण आफ्रिकादेशे एकं बस् यानं सेतुतः पतितः। न्यूनातिन्यूनं 45 जनाः मृताः। 8 वर्षीयाः बालिकायाः च गम्भीरस्थितौ चिकित्सालयं नीता। एषा सूचना दक्षिण आफ्रिकादेशस्य परिवहन विभागेन प्रदत्ता अस्ति। बस् याने 46 यात्रिणः आसन्। एषा बस् यानं बत्सानातः उत्तर लिम्पोपो प्रान्ते मोरिया नगरं प्रति गच्छति स्म। एकस्मिन् दिने सुवर्णस्य मूल्यं 1300 रूप्यकाणि वर्धितानि। सुवर्णस्य मूल्यं प्रतिदिनं वर्धमानम् अस्ति। इदानीं विवाहस्य ऋतुः प्रचलति। प्रतिदिनं सुवर्णस्य मूल्यं वर्धमानम् अस्ति। एकस्मिन् दिने सुवर्णस्य मूल्यं 1300 रूप्यकाणां वृद्धिः अभवत्। फलतः 24 कैरेट् सुवर्णस्य मूल्यं प्रति 10 ग्राम् 68,030 रूप्यकाणि यावत् अभवत्। तथैव 22 कैरेट् सुवर्णेन 10 ग्राम् कृते 63,000 स्पृष्टम् अस्ति। कतिपयेषु दिनेषु सुवर्णस्य मूल्यं 70,000 रूप्यकाणि स्पृशति इति अनुमानं भवति। पितुः मृत्योः समाचारं श्रुत्वा पुत्रः कुर्षितः पतितः। उत्तरप्रदेशस्य प्रसिद्धः माफिया प्रमुखः हृद्घातेन मृतः। कारागारे स्थित्वा तस्य हृद्घातः अभवत्। तस्य एकः पुत्रः अब्बासः सम्प्रति कासगंज कारागारे दण्डं यापयति। तस्य कनिष्ठपुत्रः उमर अब्बासः तु दिवसद्वयात् पूर्वं पितरं द्रष्टुं चिकित्सा महाविद्यालयम् आगतः। मोदी बिल् गेट्स् मध्ये चायचर्चा अभवत्। सम्पूर्णे विश्वे प्रायः सर्वे प्रधानमन्त्रिणः नरेन्द्र मोदी इत्यस्य व्यक्तित्वं ज्ञातुम् इच्छन्ति। अस्मिन् शृङ्खले माइक्रोसॉफ्ट सहसंस्थापकः बिल् गेट्स् प्रधानमन्त्री नरेन्द्र मोदी इत्यस्य साक्षात्कारं कुर्वन् अस्ति। जलवायु परिवर्तनं, AI, स्वास्थ्यं, शिक्षा, विज्ञानं, डिजिटल देयम् इत्यादीनां विषये द्वयोः मध्ये चर्चा क्रियते। विवाह अतिरिक्तः सम्बन्धः अस्ति चेत् भरणपोषणं न। उच्चन्यायालयस्य निर्णयः। विच्छेद अनन्तरं परकीया सम्बन्धः अस्ति चेत् भार्यायाः भरणपोषणं धनं न दातव्यम्। न्यायाधीशः प्रकाशचन्द्रगुप्तः एकस्य प्रकरणस्य श्रवणसमये एव एतत् निर्णयं दत्तवान्। न्यायमूर्तिः प्रकाशचन्द्रगुप्तस्य पीठिका परिवारन्यायालयस्य निर्णयं विचार्य एतत् निर्णयं दत्तवान्। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।